श्रीकृष्णी च महाभारत
शस्त्र संपाते धनुरुद्यम्य पांडवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मे च्युत यावदेता निरीक्षेऽहम् योधुकामानस्वस्थितान् कैमर्या सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहम्। य एतेऽत्र समागताः धातराष्ट्रांश्च दुर्बुद्धे हे युद्धे प्रियचिकीषवः। सञ्जय उवाच एवमुक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीषितां उवाच पाठ पश्यैतान् समवेतानुक्तान् गुरुनिति तत्र पश्यति तथान् पार्थः। पितृनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीन् सता श्वशुरान् सुहृदयश्चैव सेनयोरुभयोरपि तान् समीक्ष्यस्य पौन्तेयः सर्वान् बन्धुनवस्थितान् कृपया परया विष्टः विषीदन्निदम् ब्रवीत्। अर्जुन उवाच दृष्ट्वेम स्वजनं कृष्ण युयुत्सुं समुपस्थितम् सिदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वक्चैव पर्दह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशवः न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषां मध्ये काङ्क्षितन्नः राज्यं भोगासुखानि च।
इमेव स्थितान् युद्धे प्राणांस्त्यक्त्वा धनानि च आचार्या पितरः पुत्राः तथैव च पितामहाः मातुलः श्वशुरा पौत्राः श्यालासम्बन्धिनस्थताः जिद्धिनस्थता एतान्न हन्तुमिच्छामि ग्रतोऽपि मधुसूदनाम् अपि त्रैलोक्यराजस्य हेतो किन्नु मही कृते निहत्य धातराष्ट्रान्नः का प्रीतिः स्याजनादनम् पापमेवाक्ष्येदस्मात् हत्वैतानागतायिनः तस्मन्नार्हा वयं हन्तुम् धातराष्ट्रान् स्वबाधवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः का पादस्मान्निवर्तितुम् कुलुक्षयकृतं दोषं प्रपश्यद्बीजनादन कुलक्षये प्रणश्यन्ति कुलधर्मास्तनातनाः धर्मे नष्टे कुलं कृत्स्नम् अथ मौद्भिभवत्युत अधर्मविभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वा श्मेय जायते वा न शक्करः शङ्करो नरक आयैव कुलज्ञानां कुलस्य च पतिनि पतन्ति पितरौ येषम् लुप्तपिण्डोदक्रियाः दोषैरेतैः कुलज्ञानां वर्णशङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्चाश्वताः उत्सङ्कुलधर्माणां मनुष्याणां च जनार्दन नरकैर्नियतौ वासः भवतीत्यनुशुश्रुमः अहो बत् महत् पापं कर्तव्यवसिता वयं यद्राज्यसुखलोभेन हन्तु स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रशस्त्रपाणयं धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनस्यङ्क्ये रथोपस्तद् उपाविशत् विसृज्य सश्रं च चापं शोक विघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज
अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। धन्यवाद।